सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। यशस्वितायाः रहस्यम्। कदाचित् कश्चन युवकः साक्रटीसम् उपसर्प्य अपृच्छत्, महात्मन्, भवतः यशस्वितायाः रहस्यं किम्? अहमपि यशस्वितां प्राप्तुम् इच्छामि इति। साधु, उत्तमः सङ्कल्पः भवतः। श्वः प्रातः भवान् नदीतीरम् आगच्छतु। तीरे सञ्चारन्तौ आवां सम्भाषणं करवाव। अहं भवतः प्रश्नस्य उत्तरं तदा वदिष्यामि इति अवदत् साक्रटीसः। अनन्तरदिने प्रातः साक्रटीसेन सूचिते समये नदीतीरे उपस्थितः अभवत् सः युवकः। साक्रटीसः अवदत्, हितकरः आतपः अस्ति। नदीजले किञ्चित् कालं तिष्ठाव। ततः भवतः प्रश्नस्य उत्तरं कथयिष्यामि। युवकः एतत् अङ्गीकृतवान्। ततः तौ सम्भाषणमाणौ नदीजले पदं स्थापितवन्तौ। यदा जलं भुजपर्यन्तं दृष्टं तदा साक्रटीसः गमनं स्थगयित्वा तरुणं हठात् पातयित्वा जले अमज्जयत्। अनिरीक्षिततया प्रवृत्तायाः एतस्याः घटनायाः कारणात् सः तरुणः दिग्भ्रान्तः। साक्रटीसस्य ग्रहणात् मुक्तिं प्राप्तुं सः बहुधा प्रयत्नम् अकरोत्। 2-3 निमेषानन्तरं सः तरुणः साक्रटीसग्रहणात् कथश्चित् मुक्तिं प्राप्य दीर्घं निश्वासितवान्। साक्रटीसः तु किमपि न प्रवृत्तम् इव व्यवहरन् नदीतः बहिः आगत्य ततः प्रस्थितवान्। युवकः वेगेन पदानि स्थापयन् तम् अन्वसरत्। पदानि स्थापयन् एव साक्रटीसः अवदत्, जले निमग्नः भवान् उद्गमनाय बहुधा प्रयत्नम् अकरोत्। महता प्रयत्नेन यशस्विता सम्पादिता अपि। यशस्विता प्राप्तेः एतत् एव रहस्यम्। यशस्विता परिश्रमम् अपेक्षते, सङ्घर्षप्रवृत्तिम् अपेक्षते। श्रद्धा, प्रयत्नः, परिश्रमः, सङ्घर्षप्रवृत्तिः इत्येते एव यशस्विताप्राप्तेः उपायाः। एतेषु यदि एकः अंशं न स्यात् तर्हि यशस्विता न प्राप्येत्।